గోవింద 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 ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्त्यद्भिः अद्भिर्हवीगुंषि अद्भिरित्यद्भिः हवीगुंषि प्रोक्षीः औक्षीः केनापः अप इति ब्रह्मणा ब्रह्मणेति इति ब्रूयात् ब्रूयादद्भिः अद्भिरित्यद्भिः ह्येव देव हवीगुंषि प्रोक्षति ब्रह्मणा प्रोक्षतीति उक्षति ब्रह्मणापः अप इद्ध्वा बर्हिरिति इद्ध्वा बर्हिः प्रोक्षति उक्षति मेध्यमेव एनत् करोति वेदिं प्रोक्षति उक्षत्युक्षा वै वा एषा लोमका अलोमका मेध्या यद्वेदिः वेदिर्मेध्या मेध्यामेव एणां करोति दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वेति इति आसाद्य प्रोक्षति उक्षत्येभ्यः एवैनत् लोकेभ्यः प्रोक्षति उक्षति क्रूरमिव वै वा एतत् करोति खनत्यपः अपोनि विनयति शान्त्यै पुरस्तात् प्रस्तरं गृह्णाति प्रस्तरमिति प्रस्तरं गृह्णाति मुख्यमेव एनं करोति इयन्तं गृह्णाति प्रजापतिना यज्ञमुखेन प्रजापतिनेति प्रजापतिना यज्ञमुखेन संमितं यज्ञमुखेनेति यज्ञमुखेन संमितं बर्हिः संमितमिति संमितं बर्हिः स्तृणाति प्रजा वै प्रजा इति प्रजाः वै बर्हिः पृथिवी वेदिः प्रजा एव प्रजा इति प्रजाः एव पृथिव्यां प्रतिष्ठापयति स्थापयत्यनतिदृश्यम् अनतिदृश्यग्रस्तृणाति अनतिदृश्यमित्यनतिदृश्यम् स्तृणाति प्रजयैव प्रजयेति प्रजया एनं पशुभिरनतिदृश्यम् पशुभिरिति पशुभिः अनतिदृश्यम् करोति अनतिदृश्यमित्यनतिदृश्यम् करोत्युत्तरम् बर्हिषः उत्तरमित्युत्तरम् बर्हिषः प्रस्तरं साधयति प्रस्तरमिति प्रस्तरं साधयति प्रजा वै प्रजा इति प्रजाः वै बर्हिर्यजमानः
यजमानः प्रस्तरः प्रस्तरो यजमानम् प्रस्तर इति प्रास्तरः यजमानमेव एवायजमानात् अयजमानादुत्तरः उत्तरम् करोति उत्तरमित्युत्तरम् करोति तस्माद्यजमानः यजमानो यजमानात् अयजमानादुत्तरः उत्तरोऽन्तः उत्तर इत्युत्तरः अन्तर्दधाति दधाति व्यावृत्यै व्यावृत्या अनक्ति व्यावृत्या इति आवृत्यै अनक्ति हविष्कृतम् हविष्कृतमेव हविष्कृतमिति हविः कृतम् एवैनम् येनगुम् सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् गमयति गमयति त्रेधा त्रेधानक्ति अनक्ति त्रयः त्रय इमे लोकाः लोका येभ्यः येभ्य एवैनम् येन लोकेभ्यः लोकेभ्यो नक्ति अनक्ति न प्रतिशृणाति शृणाति यत् प्रतिशृणीयात् प्रतिशृणीयादनूर्ध्वम् भावुकम् प्रतिशृणीयादिति प्रतिशृणीयात् अनूर्ध्वम् भावुकम् यजमानस्य अनूर्ध्वम् भावुकमित्यनूर्ध्वम् भावुकम् यजमानस्य स्यादुपरि उपरिव इव प्रहरति हरत्युपरि उपरिव इव हि सुवर्गः सुवर्गो लोकः सुवर्ग इति सुवहागः लोको नियच्छति यच्छति वृष्टिम् वृष्टिमेव एवास्मै अस्मै नियच्छति यच्छति नात्यग्रम् अत्यग्रम् अत्यग्रमित्यति अग्रम् प्रहरेद् हरेद्यद् यदत्यग्रम् अत्यग्रम् प्रहरेद् अत्यग्रमित्यति अग्रम् प्रहरेदत्यासारिणी प्रहरेदिति प्रहरेद् अत्यासारिण्यध्वर्योः अत्यासारिणीत्यति आसारिणी अध्वर्योर्नाशुका नाशुका स्यात् स्यान्न न पुरस्तात् पुरस्तात् प्रत्यस्येत् अस्येद्यत् यत्पुरस्तात् पुरस्तात् प्रत्यस्येत् सुवर्गात् प्रत्यस्येदिति प्रति अस्येत् सुवर्गात् लोकात् सुवर्गादिति सुवहागात् लोकाद्यजमानम् यजमानम् प्रतिनुदेत् नुदेत् प्राञ्चम् प्रहरति हरति यजमानम् यजमानमेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् गमयति गमयति न विश्वञ्चम् विश्वञ्चम् वियुयात् युयाद्यद् यद्विश्वञ्चम् विश्वञ्चम् वियुयात् वियुयात् श्री वियुयादिति वियुयात् श्रियस्य अस्य जायेत जायेतोर्ध्वम् ऊर्ध्वमुत् उद्यौति यौत्योर्ध्वम् ऊर्ध्वमिव इव हि पुगुंसः पुगुंसः पुमानेव एवास्य अस्य जायते यत् स्फेन वा वोपवेशेण उपवेशेण वा उपवेशेणेत्युपवेशेण वा यो युप्येत श्रुतिरेव एवास्य अस्य सा हस्तेन यो युप्यते यजमानस्य गोपीठाय ब्रह्मवादिनो वदन्ति
ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति किं यज्ञस्य यजमानः यजमान इति प्रस्तरः प्रस्तर इति प्रस्तरः इति तस्य क्व सुवर्गः सुवर्गो लोकः सुवर्ग इति सुवहागः लोक इति इत्याहवनीयः आहवनीय इति आहवनीय इत्याहवनीयः इति ब्रूयाद्यत् प्रस्तरमाहवनीये प्रस्तरमिति प्रस्तरम् आहवनीये प्रहरति आहवनीय इत्याहवनीये प्रहरति यजमानम् प्रहरतीति प्रहरति यजमानमेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् गमयति वि वै वा एतद्यजमानः यजमानो लिशते यत् प्रस्तरयो युप्यन्ते प्रस्तरमिति प्रस्तरम् यो युप्यन्ते बर्हिरणो प्रहरति हरति शान्त्या अनारम्भण इत्यनारम्भणः इव वै वा एतर्ह्यध्वर्युः अध्वर्युः सः स ईश्वरः ईश्वरो वेपनो भवितोर्ध्रुवासी असीति इमामभिमृशतीयम् इयम् वै ध्रुवास्याम् अस्यामेव एव प्रतिष्ठति न वेपनो भवति अग्नीरित्यग्नि इत्याह आहयत् यद्ब्रूयादगन्नग्निः अग्निरिति इत्यग्नौ अग्निम् गमयेन्निः निर्यजमानम् यजमानगुम् सुवर्गाल्लोकात् सुवर्गादिति सुवहागात् लोकात् भजेदगन्निति इत्येव ब्रूयाद्यजमानम् यजमानमेव एव सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् गमयति त्रयो ज्यायागुंसो भ्रातर आसन्ते ते देवेभ्यो हव्यम् वहन्तः अमीयन्तः सोऽग्निः अग्निरभिभेदिथम् वावस्यः आर्तिमा आरिष्यति इति सः निलायतः सोऽपः अपः प्राविशत् अविशत्तम् तम् देवताः प्रैषमिति प्रायेषम् ऐच्छन्तम् तम् मत्स्यः प्राब्रवीत् अब्रवीत्तम् तमशपत् धिया धियेति धिया त्वा वध्यासुर्यः यो मा प्रावोचः अवोच इति तस्मान्मत्स्यम् धिया
धिया धिया घ्नन्ति धिया धियेति धिया धिया घ्नन्ति सप्तः सप्तो हि हितं तमनु अन्वविन्दन् अविन्दन्तम् तमब्रुवन् अब्रुवन्नुप उपनः न आवर्तस्व वर्तस्व हव्यम् हव्यन्नः नो वः वहेति इति सः सोऽब्रवीद् अब्रवीद्वरम् वरम् वृणै वृणै यदेव एव गृहीतस्याहुतस्य बहिः परिधि स्कन्दात् बहिः परिधीति बहिः परिधि स्कन्दात् तत् तन्मे मे भ्रातॄणाम् भागधेयमसत् भागधेयमिति भागधेयम् असदिति इति यद्गृहीतस्याहुतस्य अहुतस्य बहिः परिधि स्कन्दति बहिः परिधीति बहिः परिधि स्कन्दति तेषाम् तद्भागधेयम् भागधेयन्तान् भागधेयमिति भागधेयम् तानेव एव तेन प्रीणाति परिधीन् परिधीनिति परिधीन् परिदधाति रक्षसामपहत्यै अपहत्या इत्यपहत्यै स्पर्शयति रक्षसामनन्ववचाराय अनन्ववचारायेत्यननो अवचाराय न पुरस्तात् परिदधात्यादित्यः आदित्यो हि एवोद्यन् पुरस्तात् उद्यन्नित्युदयन् पुरस्ताद् रक्षागुंसि रक्षागस्य पहन्ति अपहन्तीत्यपहन्ति ऊर्ध्वे समिधौ ऊर्ध्वे इत्यूर्ध्वे समिधाविति संविधौ दधात्युपरिष्टादेव एव रक्षागुंसि रक्षागस्य अपहन्ति यजुषान्याम् तूष्णीमन्याम् मिथुनत्वाय मिथुनत्वायेति मिथुनत्वाय द्वे आदधाति द्विपाद्यजमानः द्विपाद् यजमानः प्रतिष्ठित्यै ब्रह्मवादिनः प्रतिष्ठित्यै ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः स तु त्वयि वै यजेतयः यो यज्ञस्यार्त्यावसीयान् स्यादिति इति भूपतये स्वाहा भूपतये इति भूपतये स्वाहा भुवनपतये स्वाहा भुवनपतये इति भुवनपतये स्वाहा भूतानाम् पतये स्वाहा स्वाहेति इति स्कन्दमनु अनुमन्त्रयेत यज्ञस्यैव तदार्त्या यजमानो वसीयान् भवति भूयसीः हि देवताः प्रीणाति जामि वै वा यज्ञस्य क्रियते यदन्वञ्चौ पुरोडाशौ
पुरोडाशा उपागुंषु याजम् उपागुंषु याजमन्तरा उपागुंषु याजमित्युपागुंषु याजम् अन्तरा यजति यजत्यजामित्वाय अजामित्वायाथो अजामित्वायेत्यजामित्वाय अथो मिथुनत्वाय अथो इत्यथो मिथुनत्वायाग्निः मिथुनत्वायेति मिथुनत्वाय अग्निरमुष्मिन् अमुष्मिल्लोके लोक आसीत् आसीत् यमः यमोऽस्मिन् अस्मिन् ते देवाः देवा अब्रुवन् अब्रुवन्ना एता देवौ इमौ विपरि पर्यूहाम ऊहामेति इत्यन्नाद्येन अन्नाद्येन देवाः अन्नाद्येनेत्यन्ना अद्येन देवा अग्निमुपामन्त्रयन्त उपामन्त्रयन्त राज्येन उपामन्त्रयन्तेत्युपामन्त्रयन्त राज्येन पितरः पितरो यमम् तस्मादग्निः देवानामन्नादः अन्नादो यमः यमनाद इत्यन्ना अदः यमः पितॄणाम् राजायः य एवम् वेद प्रराज्यम् राज्यमन्नाद्यम् अन्नाद्यमाप्नोति अन्नाद्यमित्यन्ना अद्यम् आप्नोति तस्मा एतद्भागधेयम् भागधेयमिति भागधेयम् प्रायच्छन् अयच्छन् यदग्नये स्पृष्टकृते भद्यन्ति स्पृष्टकृत इति स्पृष्टकृते अवद्यन्ति अवद्यन्तीत्यवद्यन्ति यदग्नये स्पृष्टकृते वद्यति स्पृष्टकृत इति स्पृष्टकृते अवद्यति भागधेयेन अवद्यतीत्यवद्यति भागधेयेनैव भागधेयेनेति भागधेयेन एव तद्रुद्रगुं समर्थयति अर्धयति सकृदिति सकृत् अवद्यति यति सकृदिव इव हि रुद्रः रुद्र उत्तरार्धादित्युत्तरार्धात् अवद्यति यत्येषा वै रुद्रस्य दिक्स्वायामेव दिशि रुद्रम् निरवदयते निरवदयत इति अभिघारयति घारयति चतुरवत्तस्येति चतुः अवत्तस्य आप्त्यै पशवो वै पूर्वा आहूतयः आहूतय एषः आहूतय इत्याहुतयः एष रुद्रो यदग्निः यत्पूर्वा आहुतिः आहुतिरित्याहुतिः जुहुयात् रुद्राय पशूनपि दध्याद पशुः अपशुर्यजमानः यजमानः स्यादतिहाय पूर्वाः अतिहायेत्यतिहाय पूर्वा आहुतिः आहुतिर्जुहोति आहुतिरित्याहुतिः जुहोति पशूनाम् गोपीठायेति गोपीठाय मनः पृथिव्या यज्ञियमैच्छद्
ऐच्छत्सः सघृतम् घृतम् निषिक्तमविन्दत् निषिक्तमिति निषिक्तम् अविन्दत्सः सोऽब्रवीत् अब्रवीत् कः कोऽस्य आस्येश्वरः ईश्वरो यज्ञे यज्ञेऽपि अभिकर्तोः कर्तोरिति इति तौ तावब्रूताम् अब्रूताम् मित्रावरुणौ गोः मित्रावरुणाविति मित्रावरुणौ गोरेव एवावम् आवमीश्वरौ ईश्वरौ कर्तोः कर्तोस्वः स्व इति तौ ततः ततो गागुंसम् समैरयताम् ऐरयतागुंसा सा यत्र न्यक्रामत् यत्र यत्रेति यत्र न्यक्रामत्ततः न्यक्रामदिति नि अक्रामत् ततो घृतमपीड्यत अपीड्यत तस्मात् घृतपद्युच्यते घृतपदीति घृतापदी उच्यते तदस्यै जन्मोपहूतम् उपहूतगुम् रछन्तरम् उपहूतमित्युपाहूतम् रछन्तरगुंसः रछन्तरमिति रछन्तरम् सः पृथिव्येति इत्याह आहेयम् इयम् वै रछन्तरमिति रछन्तरम् इमामेव सः अन्नाद्येनेत्यन्न अद्येन उपह्वयते ह्वयत उपहूतम् वामदेव्यम् उपहूतमित्युपाहूतम् वामदेव्यगुंसः वामदेव्यमिति वामदेव्यम् सः अन्तरिक्षेणेति इत्याह आह पशवो वै वामदेव्यम् पशून् वामदेव्यमिति वामदेव्यम् पशूनेव सः उपह्वयते ह्वयत उपहूतम् बृहत् उपहूतमित्युपाहूतम् बृहत् सः दिवेति इत्याह ऐरम् वै बृहदिरामेव सः उपह्वयते ह्वयत उपहूताः सप्त उपहूता इत्युपाहूताः होत्रा इति इत्याह होत्रा उपह्वयते ह्वयत उपहूता धेनुः उपहूतेत्युपाहूता धेनुः सहर्षभेति सः ऋषभा इत्याह मिथुनमेव उपह्वयते ह्वयत उपहूतो भक्षः उपहूत इत्युपाहूतः भक्षः सखेति इत्याह सोमपीठमिति सोमपीठम् उपह्वयते ह्वयत उपहूता उपहूता इत्युपाहूता हो इति इत्याह आत्मानमेव उपह्वयते ह्वयत आत्मा हि उपहूतानाम् वसिष्ठः उपहूतानामित्युपहूतानाम् वसिष्ठ उपह्वयते ह्वयते पशवो वै वा
इडा पशून् पशूनेव देवोप उपह्वयते क्वयते चतुः चतुरुप उपह्वयते क्वयते चतुष्पादः चतुष्पादो हि चतुष्पाद इति चतुः पादः हि पशवः पशवो मानवी मानवीति इत्याह आह मनुः मनुर्हि एतामग्रे अग्रे पश्यत् अपश्यत् घृतपदी घृतपदीति घृतपदीति घृतपदी इत्याह आहयत् यदेव एवास्यै अस्यै पदात् पदात् घृतम् घृतमपीड्यत अपीड्यत तस्मात् तस्मादेव एवमाह आह मैत्रावरुणी मैत्रावरुणीति मैत्रावरुणीति मैत्रावरुणी इत्याह आह मित्रावरुणौ मित्रावरुणौ हि मित्रावरुणामिति मित्रावरुणौ येनागुं समैरयताम् ब्रह्म समैरयतामिति समैरयताम् ब्रह्म देवकृतम् देवकृतमुपहूतम् देवकृतमिति देवाकृतम् उपहूतमिति उपहूतमित्युपहूतम् इत्याह आह ब्रह्म ब्रह्मैव एवोप उपह्वयते ह्वयते दैव्याः दैव्या अध्वर्यवः अध्वर्यव उपहूताः उपहूता उपहूताः उपहूता इत्युपहूताः उपहूता मनुष्याः उपहूता इत्युपहूताः मनुष्या इति इत्याह आह देवमनुष्यान् देवमनुष्यानेव देवमनुष्यानिति देवमनुष्यान् एवोप उपह्वयते ह्वयते य इमं यज्ञम् यज्ञमवान् अवानये ये यज्ञपतिम् वर्धान् यज्ञपतिमिति यज्ञपतिम् वर्धानिति इत्याह आह यज्ञाय यज्ञाय चैव एव यजमानाय यजमानाय चाशिषम् आशिषमा आशिषमित्याशिषम् आशास्ते शास्त उपहूते उपहूते द्यावा पृथिवी उपहूते इत्युपहूते द्यावा पृथिवी इति द्यावा पृथिवी इति द्यावा पृथिवी इत्याह आह द्यावा पृथिवी द्यावा पृथिवी एव द्यावा पृथिवी इति द्यावा पृथिवी एवोप उपह्वयते ह्वयते पूर्वजे पूर्वजे ऋतावरी पूर्वजे इति पूर्वजे ऋतावरी इति ऋतावरी इत्यृतावरी इत्याह आह पूर्वजे पूर्वजे हि पूर्वजे इति पूर्वजे ह्येते एते ऋतावरी एते इत्येते ऋतावरी देवी ऋतावरी इत्यृतावरी देवी देवपुत्रे देवी इति देवी देवपुत्रे इति देवपुत्रे इति देवपुत्रे इत्याह आह देवी देवीः देवी इति देवी ह्येते एते देवपुत्रे देवपुत्रेत्येते देवपुत्रे उपहूतः देवपुत्रे इति देवपुत्रे उपहूतोऽयम् उपहूत इत्युपहूतः अयम् यजमानः यजमान इति इत्याह आह यजमानम् यजमानमेव एवोप उपह्वयते वयत उत्तरस्याम् उत्तरस्याम् देवयज्ञायाम् उत्तरस्यामित्युत्तरस्याम् देवयज्ञायामुपहूतः देवयज्ञायामिति देवयज्ञायाम् उपहूतो भूयसि उपहूत इत्युपहूतः भूयसि हविष्करणे हविष्करण उपहूतः हविष्करण इति हविः करणे उपहूतो दिव्ये उपहूत इत्युपहूतः दिव्ये धामन् धामन्नुपहूतः
उपहूत इति उपहूत इत्युपाहूतः इत्याह आह प्रजा प्रजा वै प्रजेति प्रजा वा उत्तरा उत्तरा देवयज्ञा उत्तरेत्युत्तरा देवयज्ञा पशवः देवयज्ञेति देवयज्ञा पशवो भूयः भूयो हविष्करणः हविष्करणो सुवर्गः हविष्करणमिति हविः करणम् सुवर्गो लोकः सुवर्ग इति सुवहागः लोको दिव्यम् दिव्यम् धाम धामेदम् इदमसि असीदम् इदमसि असीति इत्येव एव यज्ञस्य यज्ञस्य प्रियम् प्रियम् धाम धामोप उपह्वयते वयते विश्वम् विश्वमस्य अस्य प्रियम् प्रियमुपहूतम् उपहूतमिति उपहूतमित्युपाहूतम् इत्याह आहाचम्बट्कारम् अचम्बट्कारमेव अचम्बट्कारमित्यचम्बट्कारम् एवोप उपह्वयते वयत इति ह्वयते पशवो वै वागिडा इडा स्वयं स्वयमा आदत्ते दत्ते कामम् काममेव एवात्मना आत्मना पशूनाम् पशूनामा आदत्ते दत्तेन न हि ह्यन्यः अन्यः कामम् कामम् पशूनाम् पशूनाम् प्रयच्छति प्रयच्छति वाचः प्रयच्छतीति प्रयच्छति वाचस्पतये पतये त्वाहुतम् हुतम् प्राश्नामि अश्नामीति इत्याह वाचम् वाचमेव एव भागधेयेन प्रीणाति भागधेयेनेति भागधेयेन प्रीणाति सदसः सदसस्पतये पतये त्वाहुतम् हुतम् प्राश्नामि अश्नामीति इत्याह आह स्वगाकृत्यै स्वगाकृत्यै चतुरवत्तम् स्वगाकृत्या इति स्वगाकृत्यै चतुरवत्तम् भवति चतुरवत्तमिति चतुः अवत्तम् भवति हविः हविर्वै वै चतुरवत्तम् चतुरवत्तम् पशवः चतुरवत्तमिति चतुः अवत्तम् पशवश्चतुरवत्तम् चतुरवत्तम् यत् चतुरवत्तमिति चतुः अवत्तम् यद्धोता होता प्राश्नीयात् प्राश्नीयाद्धोता प्राश्नीयादिति प्राश्नीयात् होतार्तिम् आर्तिमा आर्च्छेत् ऋच्छेद्यद् यदग्नौ अग्नौ जुहुयात् जुहुयाद्रुद्राय रुद्राय पशून् पशूनपि अपि दध्यात् दध्यादपशुः अपशुर्यजमानः यजमानः स्यात् स्याद्वाचः वाचस्पतये पतये त्वाहुतम् हुतम् प्राश्नामि अश्नामीति इत्याह आह परोक्षम् परोक्षमेव परोक्षमिति परः अक्षम् एवैनत् एनज्जुहोति जुहोति सदसः सदसस्पतये पतये त्वाहुतम् हुतम् प्राश्नामि अश्नामीति इत्याह आह स्वगाकृत्यै स्वगाकृत्यै स्वगाकृत्या इति स्वगाकृत्यै प्राश्न्यन्ति अश्न्यन्ति तीर्थे तीर्थ एव प्राश्न्यन्ति अश्न्यन्ति दक्षिणाम् दक्षिणाम् ददाति ददाति तीर्थे तीर्थ एव दक्षिणाम् दक्षिणाम् ददाति ददाति वि वै पा एतद्यज्ञम् यज्ञम् छिन्दन्ति छिन्दन्ति यत् यन्मध्यतः मध्यतः प्राश्न्यन्ति प्राश्न्यन्त्यद्भिः प्राश्न्यन्तीति प्राश्न्यन्ति अद्भिर्मार्जयन्ते अद्भिरित्यद्भिः मार्जयन्त आपः आपो वै सर्वाः सर्वा देवताः देवताभिः
देवताभिरेव एव यज्ञम् यज्ञगुंसं सन्तन्वन्ति तन्वन्ति देवाः देवा वै यज्ञात् यज्ञाद्रुद्रम् रुद्रमन्तः अन्तरायन् आयन्सः स यज्ञम् यज्ञमविध्यत् अविध्यत्तम् तम् देवाः देवा समगच्छन्त अगच्छन्त कल्पतान्नः न इदमिति इति ते ब्रुवन् अब्रुवन् स्विष्टम् वै स्विष्टमिति सुष्टम् वै नः न इदम् भविष्यति यदिमम् राधयिष्यामः इति तत्स्विष्टकृतः स्विष्टकृत इति स्विष्टाकृतः स्विष्टकृतम् तस्य स्विष्टकृतमिति स्विष्टकृतत्वम् तस्याविद्धम् आविद्धन्निः आविद्धमित्याविद्धम् निरकृन्दन् अकृन्दन् यवेन संमितम् तस्मात् संमितमिति संमितम् यवमात्रमिति यवमात्रम् अवद्येद् यज्यायः ज्यायो वद्येद् अवद्येद्रोपयेद् अवद्येदित्यवद्येद् रोपयेत्तत् तद्यज्ञस्य यदुप च स्तृणीयादभि च घारयेदुभयतः सग्विश्वायि कुर्यात् उभयतः सग्विश्वायीत्युभयतः सग्विश्वायि अवदायेत्यवदाय अभिघारयति धारयति द्विः सम्पद्यते द्विवाद्यजमानः विवादिति द्विवाद् यजमानः प्रतिष्ठित्यै यत् प्रतिष्ठित्या इति प्रतिष्ठित्यै तिरश्चीनमतिहरेत् अतिहरेदित्यतिहरेत् अनभिविद्धं यज्ञस्य अनभिविद्धमित्यनभिविद्धम् यज्ञस्याभिविध्येद् विध्येदग्रेण परिहरति तीर्थेनैव एव परिहरति तत्पूष्णे पर्यहरन् अहरन् तत्पूषा श्रियः कान्ताय निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ।